श्री आदित्य कवचम्। ओम अस्य श्री आदित्य कवच स्तोत्र महामंत्रस्य याज्ञवल्क्यो ऋषिः अनुष्टुप् जयति छन्दसि घृणीरीति बीजं सूर्य इति शक्तिः आदित्य इति कीलकम् श्री सूर्य नारायण प्रीत्यर्थे जपे विनियोगः। उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतम् देवासुरः वन्द्यम् ग्रहस्य परिवेष्टितम् ध्यायन् स्तुवन् पठन्नाम यस्य सूर्य कवचम् सदा घृणिः पातु शिरोदेशम् सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंगे पातु च मार्तण्डो गलं पातु तविशाम्पतिः पादो प्रधनः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकः स्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् देदरूपः प्रभाकरः स्तोत्राणेन सन्तुष्टो वालखिद्यादिभिर्वृतः साक्षादेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्राह्मणा स्थापितं पूर्वं यातयाम विवर्जितं स्तत्प्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्कृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्यापि सर्वपापैः प्रमुच्यते वेदार्थ ज्ञान संपन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतम् देवासुरः वन्द्यम् ग्रहस्य परिवेष्टितम् ध्यायन् स्तुवन् पठन्नाम यस्य सूर्य कवचम् सदा घृणिः पातु शिरोदेशम् सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंगे पातु च मार्तण्डो गलं पातु तविशाम्पतिः पादो प्रधनः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकः स्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् देदरूपः प्रभाकरः स्तोत्राणेन सन्तुष्टो वालखिद्यादिभिर्वृतः
साक्षादेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्राह्मणा स्थापितं पूर्वं यातयाम विवर्जितम् स्तत्प्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकम् मुनिमध्यापयामाश प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्कृत्योऽभवत्। ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्यापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरः सदा वन्द्यं ग्रहस्य परिवेष्टितं ध्यायन् स्तुवन् पठन्नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंगे पातु च मार्तण्डो गलं पातु तविशाम्पतिः पादो वृधनः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकः स्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् देदरूपः प्रभाकरः स्तोत्राणेन सन्तुष्टो वालखिद्यादिभिर्वृतः साक्षादेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्राह्मणा स्थापितं पूर्वं यातयाम विवर्जितं स्तत्प्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकम् मुनिमध्यापयामाश प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्कृत्योऽभवत्। ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्यापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरः सदा वन्द्यं ग्रहस्य परिवेष्टितं ध्यायन् स्तुवन् पठन्नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो
हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंगे पातु च मार्तण्डो गलं पातु तविशाम्पतिः पादो वृधनः सदा पातु मित्रोऽपि सकलं वपुः वेदत्र्यात्मकः स्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् देदरूपः प्रभाकरः स्तोत्राणेन सन्तुष्टो वालखिद्यादिभिर्वृतः साक्षादेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्राह्मणा स्थापितं पूर्वं यातयाम विवर्जितं स्तत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्कृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्यापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरः सदा वन्द्यं ग्रहस्य परिवेष्टितं ध्यायन् स्तुवन् पठन्नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंगे पातु च मार्तण्डो गलं पातु तविशाम्पतिः पादो वृधनः सदा पातु मित्रोऽपि सकलं वपुः वेदत्र्यात्मकः स्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् देदरूपः प्रभाकरः स्तोत्राणेन सन्तुष्टो वालखिद्यादिभिर्वृतः साक्षादेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्राह्मणा स्थापितं पूर्वं यातयाम विवर्जितं स्तत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्कृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्यापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या
वालखिल्यादिभिर्वृतम् देवासुरः सदा वन्द्यम् ग्रहस्य परिवेष्टितम् ध्यायन् स्तुवन् पठन्नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशम् सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंगे पातु च मार्तण्डो गलं पातु तविशाम्पतिः पादो प्रधनः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकः स्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् देदरूपः प्रभाकरः स्तोत्राणेन सन्तुष्टो वालखिद्यादिभिर्वृतः साक्षादेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्राह्मणा स्थापितं पूर्वं यातयाम विवर्जितं स्तत्प्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्कृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्यापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरः सदा वन्द्यं ग्रहस्य परिवेष्टितं ध्यायन् स्तुवन् पठन्नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंगे पातु च मार्तण्डो गलं पातु तविशाम्पतिः पादो प्रधनः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकः स्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् देदरूपः प्रभाकरः स्तोत्राणेन सन्तुष्टो वालखिद्यादिभिर्वृतः साक्षादेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्राह्मणा स्थापितं पूर्वं यातयाम विवर्जितं स्तत्प्रधानं शुक्लाख्यं वेदरूपमनामयं
शब्द ब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकम् मुनिमध्यापयामाश प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्कृत्योऽभवत्। ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्यापि सर्वपापैः प्रमुच्यते। वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरः सदा वन्द्यं ग्रहस्य परिवेष्टितं ध्यायन् स्तुवन् पठन्नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंगे पातु च मार्तण्डो गलं पातु तविशाम्पतिः पादो वृधनः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकः स्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् देदरूपः प्रभाकरः स्तोत्राणेन सन्तुष्टो वालखिद्यादिभिर्वृतः साक्षादेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्राह्मणा स्थापितं पूर्वं यातयाम विवर्जितं स्तत्प्रधानं शुक्लाख्यं वेदरूपमनामयं शब्द ब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामाश प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्कृत्योऽभवत्। ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्यापि सर्वपापैः प्रमुच्यते। वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरः सदा वन्द्यं ग्रहस्य परिवेष्टितं ध्यायन् स्तुवन् पठन्नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंगे पातु च मार्तण्डो गलं पातु तविशाम्पतिः पादो वृधनः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकः स्वामिन्
नारायण जगत्पते अयातयामं तं कञ्चित् देदरूपः प्रभाकरः स्तोत्राणेन सन्तुष्टो वालखिद्यादिभिर्वृतः साक्षादेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्राह्मणा स्थापितं पूर्वं यातयाम विवर्जितं स्तत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामाश प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्कृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्यापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरः सदा वन्द्यं ग्रहस्य परिवेष्टितं ध्यायन् स्तुवन् पठन्नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंगे पातु च मार्तण्डो गलं पातु तविशाम्पतिः पादो बृधनः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकः स्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् देदरूपः प्रभाकरः स्तोत्राणेन सन्तुष्टो वालखिद्यादिभिर्वृतः साक्षादेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्राह्मणा स्थापितं पूर्वं यातयाम विवर्जितं स्तत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामाश प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्कृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्यापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरः सदा वन्द्यं ग्रहस्य परिवेष्टितं ध्यायन् स्तुवन् पठन्नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः
कंठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्गे पातु च मार्तण्डो गलं पातु तविशाम्पतिः पादो वृधनः सदा पातु मित्रोऽपि सकलं वपुः वेदत्र्यात्मकः स्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् देदरूपः प्रभाकरः स्तोत्राणेन सन्तुष्टो वालखिद्यादिभिर्वृतः साक्षादेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्राह्मणा स्थापितं पूर्वं यातयाम विवर्जितं स्तत्प्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्कृत्योऽभवत्। ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्यापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् इति श्री स्कन्दपुराणे गौरीखण्डे आदित्यकवचं श्री सूर्यार्पणमस्तु। ओम श्री भानुदेवाय नमः।